अथ श्रीमद्भागवतमहापुराणं स्कन्दं 4 अध्यायं 11 श्लोकास् 1-15। मैत्रेय उवाच निशम्य गदतामेव ऋषीणां धनुषि ध्रुवः सन्दधेऽस्त्रमुपस्पृश्य यन्नारायणनिर्मितं सन्धीयमान एतस्मिन् मायागुह्यकनिर्मिताः क्षिप्रं विनेशुर्विदुर क्लेशाज्ञानोदये यथा तस्याशास्त्रं धनुषि प्रयुञ्जतः सुवर्णपुङ्खाः कलहंसवाससः विनिस्मृता आविविशुर्द्विषद्बलं यथा वनं भीमरवाशिखण्डिनः तैस्तिग्मधारैः प्रधनेशिलीमुखैः इतस्ततः पुण्यजना उपद्रुताः तमभ्यधावन् कुपिता उधायुधाः सुपर्णमुन्नद्धफणायिवाहयः स तान् पृषतैरभिधावतो मृधे निकृत्तबाहुर्शिरोधरोधरान् निनाय लोकं परमर्कमण्डलं व्रजन्ति निर्भिद्य ययूर्ध्वरेतसः तान् हन्यमानानभिवीक्ष्य गुह्यकान् अनागसश्चित्ररथेन भूरिशः औत्तानपादिं कृपया पितामहो मनुर्जगादोपगतः सहर्षिभिः मनुरुवाच अलं वत्सातिरोषेण तमोद्वारेण पाप्मना येन पुण्यजनानेतान् अवधीस्त्वमनागसः नास्मत्कुलोचितं तात कर्मैतत्सद्विगर्हितं वधो यदुपदेवानाम् आरब्धस्थे कृतैनसाम् नन्वेकस्यापराधेन प्रसङ्गाद् बहवो हताः भ्रातुर्वधाभितप्तेन त्वयाङ्गभ्रातृवत्सल नायं मार्गो हि साधूनां हृषीकेनानुवर्तिनां यदात्मानं परागृह्य पशुवद्भूतवैशसं सर्वभूतात्मभावेन भूतावासं हरिं भवान् आराध्याप दुराराध्यं विष्णोस्तत् परमं पदं सत्वं हरेरनुध्यातः तत्पुंसामपि सम्मतः कथं त्ववध्यं कृतवान् अनुशिक्षन् सतां व्रतं तितिक्षया करुणया मैत्र्या चाखिलजन्तुषु समत्वेन च सर्वात्मा भगवान् सम्प्रसीदति सम्प्रसन्ने भगवति पुरुषः प्रकृतैर्गुणैः विमुक्तो जीवनिर्मुक्तो ब्रह्मनिर्वाणमृच्छति भूतैः पञ्चभिरारब्धैः योषित् पुरुष एव हि तयोर्व्यवायात् सम्भूतिः योषित् पुरुषयोरिह।